தசகம் 45 பாலலீலா 1ல இருந்து 10 வரைக்கும் இருக்கக்கூடிய ஸ்லோகம் வந்து அஷ்டபதி ராகம், 11th ஸ்லோகம் வந்து சாந்திரானந்த ராகம், 12th ஸ்லோகம் வந்து மோக்ஷாப்தி ராகம். अयि सबलमुरारे पाणिजानुप्रचारैः किमपि भवनभागान् भूषयन्तौ भवन्तौ चलितचरणकञ्जौ मञ्जुमञ्जीरशिञ्जा श्रवणकुतुकबाजौ चेरतुश्चारुवेगात् मृदु मृदु विहसन्तौ उन्मिषदन्तवन्तौ वदनपतितकेशौ दृश्यपादाब्जदेशौ भुजगलितकरान्त व्यालगत्कङ्कणाङ्गौ मतिमहरतमुच्चैः पश्यतां विश्वनृणाम्। अनुसरति जनौगे कौतुकव्याकुलाक्षे किमपि कृतनिनादं व्याहसन्तौ द्रवन्तौ वलितवदनपद्मं पृष्ठतो दत्तदृष्टि किमिव न विददाते कौतुकं वासुदेव। धृतगतिषु पतन्तौ उत्थितौ लिप्तपङ्कौ दिवि मुनिभिरपङ्कैः सस्मितं वन्द्यमानौ धृतमतजननीभ्यां सानुकम्पं गृहीतौ मुहुरपि परिरब्धौ द्राग्युवां चुम्बितौ च। स्नुतकुचभरमङ्के धारयन्ती भवन्तं तरलमति यशोदा स्तन्यदा धन्यधन्या कपटपशुपमध्ये मुग्धहासाङ्कुरं ते दशनमुकुलहृद्यं वीक्ष्य वक्त्रं जहर्ष। तदनुचरणचारी दारकै साकमारान् निलयततिषु केलन् बालचापल्यशाली भवनशुकविडालान् वत्सकांश्चानुधावन् कथमपि कृतहासैर्गोपकैर्वारितो भूः। हलधरसहितस्त्वं यत्र यत्रोपयातः विवशपतितनेत्राः तत्र तत्रैव गोप्यः विगलितगृहकृत्या विस्मृतापत्यभृत्याः मुरहरमुहुरत्यन्त आकुला नित्यमासन्। प्रतिनवनवनीतं गोपिका दत्तमिच्छन् कलपदमुपगायन् कोमलं क्वापि नृत्यन् सदय युवति लोकैः अर्पितं सर्पिरश्नन् क्वचन नवविपक्वं दुग्धमप्यापिबस्त्वम्। मम खलु बलिगेहे याचनं जातमास्ताम् इह पुनरबलानाम् अग्रतो नैव कुर्वे इति विहितमतिः किं देव सन्त्यज्य याञ्चाम् दधिकृतमहरस्त्वं चारुणा चोरणेन। तव दधिघृतमोषे घोषयोषा जनानाम् अभजत हृदि रोषो नावकाशं न शोकः हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं समम शमय रोगान् वातगेहादिनाथ। शाखाग्रेत विधुं विलोक्य फलमेत् यम्बां च तातं मुहुः सम्प्रात्यात तदा तदीय वचसा प्रोक्षिप्त बाहौ त्वयि चित्रं देव शशी सते करमगात् किं ब्रूमहे सम्पतः ज्योतिर्मण्डलपूरिता किल वपुः प्रागाविराड्रूपताम्। किं किं बतेदमिति सम्भ्रमभाजमेनं ब्रह्मार्णवेक्षणममुं परिमज्यतातं मायां पुनस्तनयमोहमयीं वितन्वन् आनन्दचिन्मय जगन्मय पाहि रोगात्। नारायण अखिल गुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द।